श्री महागणाधिपतये नमः। श्री महासरस्वत्यै नमः। श्री गुरुभ्यो नमः। जय गुरु दत्तात्रेयाय नमः। दत्तात्रेयं महात्मानं वरदं भक्तवत्सलं पवन्मात्यहरं वन्दे स्मृतगामी सनोवतु दीनबन्धुं कुपासिन्दुं सर्वकारणकारणं सर्वरक्षाकरं वन्दे स्मृतगामी सनोवतु शरणागत दीनार्थ परित्राणपरायणं नारायणं विभुं वन्दे स्मृतगामी सनोवतु सर्वानन्दहरं देवं सर्वमङ्गलमङ्गलं सर्वक्लेशहरं वन्दे स्मृतगामी सनोवतु ब्रह्मण्यं धर्मतत्त्वज्ञं भक्तकीर्तिविवर्धनं भक्ताभीष्टपदं वन्दे स्मृतगामी सनोवतु शोषणं पापपङ्कस्य दीपनं ध्यानतेजसः तापप्रशमनं वन्दे स्मृतगामी सनोवतु सर्वरोगप्रशमनं सर्वपीडानिवारणं विपदुद्धरणं वन्दे स्मृतगामी सनोवतु जन्मसंसारबन्धनं स्वरूपानन्ददायकं निःश्रेयसपरं वन्दे स्मृतगामी सनोवतु जयलाभयसः काम धातुर्दत्तस्तवं भोगमोक्षपदस्येमं प्रप्रदयतु सुकृति भवेतु श्री गुरु दत्तात्रेयाय नमो नमः। ఈ వీడియో నచ్చినట్లయితే ఈ వీడియో లైక్ చేయండి, షేర్ చేయండి, మన ఛానల్ సబ్స్క్రైబ్ చేయండి. సర్వే జన సుఖినో భవంతు.